ग्लों गम गणपतिये वरवरदा सर्वजनमे वसमानय स्वां त्रिनिङ्क्लीं ग्लं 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 गम गणपतिये वरवरदा सर्वजनमे वसमानय स्वां ओम श्री वाल्मीकमणये नमः स्वाहा ओम वाल्मीकमणये नमः स्वाहा ओम श्री श्रीरामचंद्र परब्रह्मणे नमः स्वाहा ओम श्रीरामचंद्र परब्रह्मणे नमः स्वाहा ओम श्रीं सीताय नमः स्वाहा लम लक्ष्मणाय नमः स्वाहा ओम भरताय नमः स्वाहा ओम शत्रुघ्नाय नमः स्वाहा ओम ह्रीं हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं हरिमर्कटमर्कटाय स्वाहा ओम ह्रीं हरिमर्कटमर्कटाय स्वाहा ओम त्रीं त्रीं ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम इच्छर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे सप्तदश सर्ग प्रारम्भः ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः कुमुदषडम्भो निर्मलो निर्मलस्वयं प्रजामुनिवर्चन्द्रो हंसो नैलिमोदकं स्व ओम ओम ऐं आं ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम साच्यव्य कुर्वन् सा प्रभया निर्मलप्रभुः चन्द्रमा असिभिः सीतैः शिशेव वनात्मयं स्व ओम ऐं ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम सा ततर ततसितां पूर्णनिर्वाण शोकै भारैरिवान्यस्तां भारयेन वामसे स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम ददृक्ष्मणो वैदेहि हनुमान् मारुतात्मजः सा ददर्श विदूरस्तारक्षि घोरदर्शनः स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स्व ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम एकाक्षीमे कर्णं चाकर्णं प्रावरणां तदा अकर्णां चिङ्गस्यामचिगस्तस्वराजगां स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधय साधय स्वाहा अतिज्ञातंगिजातनदिर्सुरोधरां दस्तकेसिंगसा तदा केसिंगेसिकमलधारणीं स ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लम्बकर्णललाटञ्जालम्बोदरपयोधरां तुम्बोष्टि लम्बोष्टि जुम्बगोष्ठी चालमश्चालमजानकीं स ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम ह्रस्वदीर्घां दर्गाः तथा गुभ्यां विकटां भावनां तथा कराळिवक्रवक्त्रां च विङ्गाढ्ये विकृतार्णां स ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम विकृता विङ्गला काळेः क्रोधनः कलहप्रियाः कालाय समसूला कोटमुद्गर्भाणिनः स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वराहमर सार्तूलामिषा शिवामुखे गयोष्टिबाधिश्च निकात सरसापरः स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एकहस्तैकबाधिश्च करिकर्णस्वकर्णिकाः गोकर्ण्यस्य कर्णिचा तथा हरिकर्णीय तथा पराः स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दिनासादिनासश्च अनासादिनासश्च चेद्यादिनासा विनाशकः गजनवस्तश्च गलाढोच्चसनासकः स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्य पादा महापादा गोपादाः पादचूलिकाः अतिमात्रश्रीग्रीवोतिमात्रकुचोदरे स्व ओम आगच्छागच्छायं ह्रीं चामुण्डाय विचैरीं स ओम ऐं आं ह्रां ह्रीं रों रैं रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा
अतिमात्रश्च नेत्रश्च दीर्घजिह्वा नखासदा जामुके स्तमुखे गोमुखे शुक्रमुखे स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्व ओम ऐं आं ह्रां ह्रीं ह्रों रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम अयोष्टके पादश्च राक्षसी घोरदर्शनः शूलमुत्कृपास्ता च घोरदनः कलाप्रिया स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्व ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वां कराळे कराळाधूमगिरिश्च राक्षी विकृतारणः विबन्धि सदापानं सदा मां सासुरप्रिया स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्व ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व मांसोडिक्ताङ्गे मांसोडभोजनाः तत्र सेविश्रेष्ठारो महर्षदर्शनः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व स्कन्दमधुभासिन्यां परिवारि वनस्पतिं दशदात्वा च धाम देवी राजपुत्रीं विनन्तां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व लक्षयामास लक्ष्यान् हनुमान् जनकात्मजां निष्प्रभां सुखसंततां लसङ्कलमूर्तियां स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व क्षेण पुण्याक्षतां भूमौ तारान् निपततां वा चारित्रविपदे सज्जां वरतु दर्शनतुर्कथां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व पोषणे रत्तमरिवाणे अमृतवात्सल्यभूषणां रक्षात् समृद्धां बिन्दुविचिवनाकृतां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व युधां विषम समृद्धां मध्वाङ्गजबुधिं चन्द्ररेखामयोधन्ते शारदा प्रेमवा तदं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व क्लिष्टरूपां स्नुतस्यात् अयुक्तां वल्लकीं सीतामृतुषेक्तां अयुक्तारक्षीवसे स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व अशोकवनिकापञ्चे शोकसागरमप्रदां ताभिः पर्वता तत्र सक्रां विवरोहिणीं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ददर्श हनुमान देवी लतां कुसुमाभा सामलेन चिदिक्तांगी विभूषा जपिलंकृता मृणाली भक्तिदेवा विभूति जस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व मलिनेन तपस्त्रिणा परिकृष्टे मौनी समृतामृषावक्षे ददर्श हनुमान् कविः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व तां देवीं दीनमदिनाम् अर्दीनामूर्तिसा रक्षतां शैलशीलेन सीताम् आश्रितलोचनां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व तां दृष्ट्वा हनुमानसिता मृगसावनिवेक्षणां मृगकन्यवतस्तां रक्षमाणः समन्दधस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम देहन्तीं निःश्वासे पुष्टान् बलवतारणः संघातशोकानां दुःखस्यान्तिवस्थितां स्व दुःखस्योर्विमोचितां स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व तां क्षमां सुभक्ताङ्गी विनावरणशोभनीं पराहर्षमतुलं लेभे मोहरती परीक्षिपीदिलीं स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व मर्च्यान् सुसृणीतां दृष्टां दृष्टां ममो जन्मां तत्राणं चक्रे च राघवं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व नमस्कृत्याय च रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शमृष्टो हनुमान् समृद्धो भवतः स्व ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडा ये विचेरिम स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वामिच्छे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदराकांडे अष्टादश सर्ग प्रारंभः ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम हौस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तदा विप्रेक्षमणश्चावनं पुष्पदपात् भूमचनश्च विधिः विचिन्वतश्च वैदिः किञ्चिदिष्टानि सा भूतस्व ओम आगच्छागच्छामि निङ्क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्व ओम षडङ्गवेदिषां कृतु प्रवर्याजनां शुस्रावा ब्रह्मोषाञ्च विरात्रे ब्रह्मराक्षां स ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वादमङ्गलभादित्रे शब्दे स्तोत्रमनोरहे परावचित महाभूत सिक्रिवो महाबलस्व ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा विभच्यतः कलं राष्ट्रेन्द्र प्रतापान् शस्त्रमाल्यमृतो वैदिः अन्वचिन्तयेत् स्व ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा पुरुषं नियुक्ता सस्या भद्रेण मदोत्कटः सुतं राक्षङ्गामं शशिकात्मने गुहितं स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सा सर्वाभरणो विप्तो विभ्रासि अनुत्तमं ता नगे भुवि सुस्तां सर्वो पुष्पबलोपगैः स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा वृतां पुष्करणी विच्चा नाना पुष्पोपशुभदां सदा मुदैस्वियागैः विचित्रां प्रभाद्भुतां स ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा मृगैश्च विदेः जुष्टां दुष्टमनोरहे वेदी सम्प्रीक्ष्मणश्च मणिकाञ्चनतोरणः स्व ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा नाना मृगगणा किरणबलैः प्रवृतावृतम् अशोकवनिकामेव प्रावसंसतु ध्रुवं स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अङ्गनासदन्तु तम वजन्तु मनुव्रजन् महेन्द्र मविबलिश्चं देवेन्द्र योषधस्व ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा दीपिकाः काञ्चिनी काञ्चे जग्रो तत्र योषधः पालवीजनस्तजातालवन्तानि जपरः स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा काञ्चने अभिभृङ्गारैः जहुरुसलिलमकृतः कुण्डलाग्रान् गुरुसे पुरुषीं चैव कुर्यान्या वृषतो यो स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा काचिदत्र महिंसानि पूर्णापानस्य पामनि दक्षिणानैव तथा चक्राः पाणिनः स्व ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा राज्यं समृद्धिकासं चत्रं च पूर्णशशिप्रं समर्णदण्डामपरा कुरुहिता पृष्ठतो यो स्व ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा निद्रामुदभरिताक्षोरावणाश्चोत्तमाः स्त्रियः अनुजग्मपतिं वीरं घनं लज्जितलता इव स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा व्यावृतहरकेयूराः समामृदितवर्णिकाः समागणदकेशान्ता सुषेदवदनः सदा स्वाहा ओम आगच्छागच्छामि निङ्क्लीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास कवरिम हीस कवरिम हूस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा
गूर्णन्त्योमतिशेषेण निद्राय च सुमान्नाः स्वेदकुलष्टङ्कुसुमाः सुमाल्या कुलमूर्धया स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं सा ओम ऐं आं ह्रां ह्रीं ह्रैं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रयातुं नैरिद्वतिं नार्यो मधुरलोचनाः भूमानस्य कामश्च पर्यावर्या समन्वयः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सच्च कामवरादिनः पतिस्था महाबलः सीतां सिक्तमनां दो मन्दां जतिगतिर्भुवो स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तत्काञ्चनादं चानुपुराणं जनस्वरं सुस्राभा प्रमोस्त्रीणां सा किमारुतात्मज स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ताम् अदे तं च प्रतिकर्माणा जिञ्ज बलपुरुषं द्वादशमनुप्राप्तं तदर्श हनुमान् कविः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दीपिकाभिः समन्ता अवभासितं गन्धतैलवसक्ताभिः द्रिमणाभिरग्रतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कामधुर्पमदैर्युक्तं यमताम्रायुधक्षणम् अशोभत विशालक्ष समक्षम गंधर्पम अभिविद्ध सरासनं स्वाहा आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उदुदप्रदामेरभं अरोजवस्त्रवतं शैलीलमनगृक्षतं विक्तं सक्तभङ्गदय स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तं पत्रविडबीरिणः पत्रपुष्पगणावृतः समीपं सङ्क्रान्तुं नित्यातुं चक्रवे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अवेक्षमाणस्तुतोदर्शकमुनिरः रूपयमन सम्पन्नां रावणावरस्त्रियः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ताभिः प्रवृद्धा राजासुरूपा महायशाः तन्मुरुगादिजसङ्गष्टं प्रविष्टं परमदावनं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शिवो विचित्राभरणः शङ्करुणो महाबलः तेन विश्रावसपुत्रः सदृष्टो राष्ट्राधिपः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पुरतः पर्वणाराभिः ताराभिर्विचन्द्रमाः तं ददर्श महातिजा सेजोवन्तु महाकविः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा स्वयमेव पुरा सेदे प्रमज्ये गृहोत्तमे अवप्लुतो महातिजा हनुमान् वार्तात्मज स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा तदा पृथकृतिजा निर्दूता तत्शेषा पत्रगुह्यान्द्रेजिक्तो हनुमान् समृतो भवत् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा ताम् असिधिसां तां सुस्तुरणी समृद्धस्तरीं दुर्दृष्टुभाभङ्गा उपावर्तत रावणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीके सुन्दराकाण्डे 19 सर्गप्रारम्भः ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः
हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तस्मिन्नेव तत् काले राजपुत्रीमनन्ता रूपयवन सम्पन्ना भूषणोत्तमूषितं स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडाये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ततो दुष्टा वैदेही रावणं राक्षाधिपं परावेव परारोहे प्रवादे कदये यदा स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा अच्छोदरमोराभ्यां बहुभ्यां भजोदर उपविष्टा विशालक्ष्यरुदन्ति वर्वन्नि स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तस्य ग्रीवस्वैदिः रक्षसां रक्षिगणैः ददर सिद्धीनां दुःखार्तां नावंसन् महार्णवे स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा साधय स्वाहा अश्वमृतयवासीनां धरण्याः सिंहदवर्तां चिन्नां प्रबुदितो मुभो शिखां विवनस्पदे स्वाहा शिखां वनस्पदे स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा बालमण्डन चित्रांगी मण्डनारु मण्डतां पुरडालि वक्दिक्तिभा विभूतिर्विभूतिज स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा समीपं राजसिंहस्य रामस्य वित्तात्मनः संकल्पमयि संयुक्ते यान्ति मनोरथैः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सुष्ठिन्धीरुतामेका ध्यानसुखपरायणां दुःखस्यान्धमस्तिन्दिं रामारमनुव्रतां स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा वेष्टमानां तथा विष्टां पाण्डकेन्द्र उधूमिव धूप्यमाना गृहेणिव रोहिणी धूमके स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हिस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा वृत्तशैलकुले जातम् आचार उद्धारके पुनः जतां विचतुष्कले स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा आभूतेन अपवादेन कीर्तिं निबद्धतामिव आम्राय नमोयोगिना विद्यां प्रसिद्धामिव स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सन्नामिव महाकीर्तिं श्रद्धामिव विमानतां पूजां मरीक्षाणाम् आसामृद्यतामिव स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा अयितेमि विद्यस्ताम् आज्ञां प्रद्योतामिव दीप्तामिव दिशङ्काले पूर्जा वपहतामिव स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा पद्मिनीमिव विद्वस्ताम् हतसुरुचमुमिव प्रभामिव तमोदस्ताम् उवाक्षीणां पाक्षीणामिवापघां स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा वेदेमेव परामष्टां शान्ताग्निशिखामिव पौर्णमासीं उमानसीं राहुकेस्तुन्दमण्डलां स्वाहा ओम आगच्छागच्छायं ह्रीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा उत्कृष्टवर्णकमलां वित्रासित विहाङ्गमं हस्तिहस्तपरामुष्टाम् आकुलां मद्नीमिव स्वाहा ओम आगच्छागच्छायं ह्रीं
चामुंडा ये विचेरिम स्वा ओम ऐं आं ह्रां ह्रीं ह्रैं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्येणि शीघ्रं साधय स्वा पति शोक तुरासुष्कां नदी विश्रामितां या परया भुर्जाहिनां कृष्णमक्षणसामि भस्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रैं ह्रौं रः हास कवरे में हिस कवरे मुहस कवरे मुहस कवरे में सहा कवरा और सर्वकार्याणि शीघ्रं साधय सदयस्वा सा कुमारी सुचितांगे रत्नागर बगुरोचितां तप्यमेनां वाणिना प्रणाली मृचुरोत्रतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास कवरे में हिस कवरे मुहस कवरे में सहा कवरा और सर्वकार्याणि शीघ्रं साधय सदयस्वा गृहीतामर्धा समे यदुपेन विना कृतां निस्सन्देह दुःखार्था गजराज वधूमिव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा एकया दीर्घ्यामिन्या शोभमानामित्ततः नीलया येन हृदापाय वनराजमहीमि भस्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा उपवासेन सुखेन ध्यानेन च भयेन च परीक्षाणां गुरुसादेन अल्पहारात् बोधनां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा अयाजमानदुःखर्ता प्राञ्जलि देवतामिव भावने रघुमुक्तिस्य दशग्रीवपराभवं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा समीक्षमाणारुत्तामनन्तीं स्वच्छताम्रायत शुक्ललोचनाम् अनुव्रतां राममतीं विधिनीं प्रलोभयाम स्वदाय रावणः स्वाहा इत्यर्थे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे विंशस्वर्गप्रारम्भः ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा सा तामतिव्रतादीना निरानन्दातपुस्तिनी साकारे मतिर्वाक्ये स्वादर्शित रावणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा मां दुष्टानगरासुरो गोमानसुरोधराम् अधर्षान्नव महात्मानं मायानुतिमिश्चे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा कामयत्वां विशालक्षे ओमन्यस्मां प्रिये सर्वाङ्गुणसम्पन्ने सर्वलोकमनोहरे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा देहिकस्य मनुष्या वा राक्षसः कामरूपिणः व्यवसर्पतु ते सीते भयं स्वमवस्थितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा सधर्मो रक्षाभिरो सर्वदैव नमस्यः गमनं भावरस्त्रीणां हरणं सम्भ्रमाद्यवा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा एवं चैतदे कामान्तु नत्वां सञ्चाज्यमेदिने कामं कामशरीरे मे यदा कामं प्रवर्तां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा देवीने वयंकार्ये वै विश्वासि प्रिये प्रणस्वेन तत्वेन मैवं भू शोकलाल स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा एकवेण धरास्याय ज्ञानमलिनम ब्रह्मास्थानविभासस्य नैतान्योपायिकानि ते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय सदयस्वा विचित्राणि च माल्यानि चन्द्रागराणि च विविधानि च वासानि दिव्य आभरणानि च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रौं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहगव्रः
मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा महार्वाणि च बाणानि सेना आसनानि जागेतुं मुच्यञ्च वाज्यञ्च लभं मां प्राप्य मयि दिले स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा श्रीरत्नमसवैवं भूः कुरुगात्रेषु भूषणं प्राप्याहे कदुन्नुस्यो समानुसुगृहे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इदं ते चारु संजातं यवनं यद् वर्तते यदधीतं पुनर्निधि श्रोत्रः शीघ्रमिपां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्वां कुरुत्वा वृतमन्येरुपगत्वा सा विश्वसृष्टो नहि रूपात् मन्या सवास्योदर्श्रे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्वां समासस्य वैदेहीरूपयमनसारिणीं कः पुमानधुवत्यदा साक्षात् पितामहः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यज्ञात् पश्यामि देगात्रं सीतां चित्तसाने तस्मिन् पुरुषस्तृणे चक्षुर्मौनिवच्यते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भव मैथिली भार्या मे मेरावसर्या बहुवीनां उत्तोस्त्रिणा आवर्ताना मितुतः सर्वसा मे वद्रन्ते ममाग्राहि महिषीव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लोकेभ्यो यानि रत्नानि सम्प्रमाद्यावृतानि वे तानि मे वीर सर्वाणि राज्यं च तदहञ्चिते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विजित्य पृथ्वी सर्वा नानाग्रहवाल्लीं जनकाया प्रदस्यामि तव हेतुविलासिने स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नैवस्यामि लोकोऽन्यं यो मे वृतो भवेत् पश्चिमे समृद्धिरः अपृदन्तमाहवे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा असंकुरुत् संयुगावग्ने मया विमूर्तध्वजाः असक्ताः प्रतिनिकेषु साधु मम सुरासुराः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इच्छाया कृतामज्जा परिधिकर्म तवोत्तम सुप्रभान्युसञ्जातः तवाङ्के भूषणानि च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधु पश्यामि रूपं सम्यक् मृतकर्मणः परिधिकर्मां समिक्तं दाक्षायण्येन वरान्नः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पक्षं भोगान् यथकामं पेपभिरमस्य यथेच्छं च प्रीत्यं त्वं पृथिवीवा दानानि च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ललस्तमहि विस्त्रब्जा दष्टामाज्ञापयस्या मत्प्रसादललन्ता वन्दवास्तव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकप्रः
मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा बुद्धिं मां रवस्यात्वं श्रियं मुद्रा यशस्वी मे किं करिष्ये श्रामेण सुभगे चिर्वासा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा निक्षिप्तविजोरमा गर्दश्रीवनगोचरः प्रतिसन्धिलसायिजा शङ्के जीवतवान् वा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नहि वैदेही रामस्त्वां दुष्टं माप्यफलप्सिदे पुरो बलाके असदेः भोगे जयसिने जवावृतं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नाचाभिमं हस्तान्त्वं प्राप्तुं प्राप्तुराघवः हिरण्यकशिपो कीर्तिं इन्द्रः सदामि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चारुस्वदे चारुधति चारणेत्री विलासिनी मनोहरसिभि भीरुः सुपर्णः पर्णकं यदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा क्लिष्टकोशे व्यसनां तरणीवलङ्कृतां त्वां दुष्टादिषु रतिं लोपलभाम्यहं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अन्तःपुर निवासिन्या श्रिया सर्वगुणानुतः यवश्चो सर्वस्य ऐश्वर्यं कुरुजानकी स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मम श्रीयशान्ता त्रैलोक्यपुरवरा श्रियः तास्वामर्धरिष्यन्ते श्रियाप्सरसो यदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यानि वैश्रेणी सुब्रो रत्नानि दानर्जा तान् लङ्कान् शुश्रूणि मां समर्च्यदा सुखं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा न रामः संसादिभिः न बलेन न विक्रमेः न देनेन मया तुल्यः तेजसा यस्सा विवा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पिबे विवहर रामस्वभोगान् धारणीचिं मृदिशां विधिनिं च मयि लालन यदि सुखत्वं तये समाचलन्तु बन्धुवास्य स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कुसुमिततरजालसंदधानि परमरयुतान समुद्रतीरजानि कनकमेखला हरभूषिताङ्गी विहामया सा वैरकाननानि स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे एकविंश स्वर्ग प्रारंभः ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधय साधय स्वाहा तस्य तुसनुसुता सीता रौद्रस्य रक्षसः सीता रौद्रस्य रक्षसः अर्थधीनासनेर्वच स्मृतिवाचासनेर्वच स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तुक्कार्तारुदासिता विप्मानतपुष्टिनी चिन्तयन्ती सुवरारोह पतिमे प्रतिव्रता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तृणु अन्तरतं कृत्वा प्रत्युवा सुचिस्पदा निवर्य मनोमतः सुजने क्रीतामनः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नमां प्रार्थितं युक्तं सुसिद्धां वापकृत्वा कार्यं न मया कार्यम् एकवत्सा विगर्वितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कुलं सम्प्राप्त्या पुण्यं
कुले महति जातया एवं मुक्ताद् विधिः रावणत्वं स्तने स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राक्षसः पुरुषः कृत्वा भूयो विजन्मप्रीत् नो वैकी भार्या परवार्य सतीतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा हेवि चैरीं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधु धर्म भवेच्छस्व साधु साधुभर्तुं जरा यथा तव तदेन्वेषां तारारक्षासिराजरा आत्मनां भाकृतं सेषु दारेषु रम्यतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अतुष्टं शेषु दारेषु जबलं जलतेन्द्रियं नयान्तेन् निकुर्तिं प्रज्ञा परधारापरावहं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यः सन्तो न वासन्ते सतो वा न नृत्ते तदा वृद्धा गोजा बुद्धि आचारवर्जिता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वचोमिच्छाप्रणीतात्मा पद्यमुक्तमिच्छक्षणैः राक्षसानाम् अभावय तं वा न प्रतिपृच्छे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अकुरुदात्मनमासाद्य राजानमणीयरथं समृद्धानि विनश्यन्ति राष्ट्रान् नगराणि च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदीं त्वा समास्य लङ्कारत्नौ शङ्करा अपरदात् वैकेश्च नाचिरा विनश्यति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सुकृतेः अन्यमानश्च रावणः दीर्घदर्शनः अभिनन्दित भूतानि विनेशुभकर्मणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवत्माम्बकर्माणि वृक्षन्तान् कृता जनाः दुष्टदर्शनं प्राप्तो रौद्रीत्येव ऋषिधा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम लो संख्या लोभितुं नः ऐश्वर्येण धनान् वा अनन्यारामेणं भास्करेण प्रभावितः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उपधाय वजंश्च लोकनाथश्च सत्कृतं कथं नो वदिष्यामि पूजमन्यस्य कस्यचित् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आहा गोपैकी भार्या तस्य वसुधापते वर्तस्नातस्य विप्रश्च विद्येवित्तात्मनः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधु रावण रामेणां मां समानाय दुःखदां वने वासिदिया स्वार्थं कर्णे गजाद्भं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मित्रं मोहयिक कर्तुं रामं साना परीप्सदा वदं चानिचितो घोरं तयासो वृषार्षभ स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वदि सः धर्मज्ञा शरणागतवत्सलः तेन मैत्रीभिवते यदि युवतिमिच्छसि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा एवि चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः
हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रसादय स्वतं चैनं चिरनागधवत्सलं मां चैस्वा प्रीतो भूत्वा निर्यादयितुमार्षे स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवं इति सस्ते साम्प्रदाय रुगोत्तमे अन्यदा त्वं हि कुर्वाणो मदं प्राप्य रावणः स्वाहा ओम आगच्छागच्छा ओम ऐं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वर्जयेत् वज्रमुच्चुष्टं वर्जयेदन्तस्थिरं तदिदं तु न संकृतो लोकनाथ स राघवः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रामस्य धनुषशब्दं सुरोक्षित महास्त्रं शतकरोतु शतकरस्तु विसृष्टस्य निर्घोषणश्रेणिव स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं गच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एह शीघ्रं सुब्रह्मणो ज्वलिता शिवोर्गाः इषवो निपतिष्ठन्ति रामलक्षणलक्षणा स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रक्षांसि परिविघ्नन्ता पुर्यामासं समन्ततः असम्पादं करिष्यन्ति पन्तत गङ्गवास स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राक्षसेन्द्र महासर्पान् स रामगरुडमहन् उद्धरेक्षत वेगेन पैनिते वोर्गान् स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अपरेक्षित मामृता तदशीघ्रं असुरेभ्यः स्वयं दीप्ताः विष्णु श्री विक्रमे स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा जनस्थाने तस्थाने इति रक्षामले अशक्तेन दर्यारक्षः कृतु मे दासुदावहि स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आश्रमं तु दयाशून्यो प्रविश्य नरसिंहो गोचरं गतियोगिताः अपनीत्याधमः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नहि गन्धमुपाग्राय रामलक्ष्मणयोस्तया शक्यं सुन्दारशिले सुतं सोनं सौर्दाल्यः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्य ते विग्रहीतव्यं योगग्रहणमस्तुरं वृत्तस्य वेन्द्रबाहुभ्यां बाहुरेकस्य निग्रहः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा क्षिप्रं तपसा नादो मये रामा सुमित्रेण सह तोयल्पिमादित्य प्राणनाथः सिद्धेश्वरैः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा गिरिं कुबेरस्य गतो वदायव सभाङ्गतो वा वर्णाश्रज्ञः असंशयं दासने मोक्षे महाद्रुमः कालः तु असनेरिव स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे द्वाविंशः सर्गः प्रारम्भः ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सीताया वचनं श्रुत्वा पुरुषं राक्षादिभः परित्युवाच सीता विपर्यं परिदर्शनां स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सहाकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा
यदा यदा सान्त्वयिता अस्य स्त्रीणां तदा तदा यदा यदा प्रियमक्ता हरिवो तदा तदा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डा हे विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सन्नीचिरे कर्तुं तयः सुमुचितं विदुरतो मार्गमसाध्य हयानि उत्सारदे स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डा हे विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा वामकामो मनुष्याणां यस्मिन् किल निबध्यते येनेतस्मिन् स्थिरं कुरस्यः स्नेहस्य किलजायते स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा एतस्मात् कारणानत्वा ज्ञात्यां हरानेव धार्मनारुं विद्या प्रजावर्जितेरतं स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा पुरुषाणि यवाक्यानि यानि यानि पुरुषीमिमां तेषु तेषु वधुयुक्तः तव मैथिलीदारुणः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा एवमुक्त्वा द्विधिः रावणो रक्षाद्वः क्रोधसंभ्रम संयुक्तः सीता उत्तरमब्रवीत् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तौ मासो रक्षितो विमे यो वदेस् मया कृतः ततसैनवारः ममात्मं मर्वन्नि स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ऊर्ध्वदाभ्यां मासाभ्यां भर्तारं मम निश्चितं ममात्मं प्रार्थना सर्दा आरवन्द महानसे स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तां तज्जमाना सम्प्रेक्ष्य राष्ट्रेन्द्रजानकीं देवकेन्द्रकन्यास्य विक्षेद विकृते क्षणा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ओष्ट्रप्राकारे अपरा भक्तिर्नेत्रे तदापरा सीतामस्वास्यामसु तर्जितां तेन रक्षसा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ताभिः विश्वासुदासिता रावणं राक्षात् भूमवाचात्मितमग्यं वृत्तसौन्दर्यगर्वितं स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा नूनं न ते जनः कस्य निश्चयः श्रेयः सदा निवारयति यन्नात्मां कर्मणो अस्मात् गर्वधातु स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा मां हि धर्मात्मनपत्नीं सचीं सचीवतेः तत्त्वं त्रिश्लोकेषु प्रार्थये मनसाभिः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा राक्षसाधमराभश्चा भार्यामित्ये सह उक्त्वा वा अपि यत्पापं वा गता तस्य मोक्षे स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा यदा तृप्तशमातङ्गः सस्यस्युतो वने तदा द्विर्दद्रामः त्वं नीच सस्मतः स्फुरतः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सा त्वमिष्टाग्रातं वै क्षिपणैलस्य शिष्योदुष्यन्दश ता उपगच्छे स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा इमे तेन कुरुरे विरूपे कृष्णमङ्गले क्षितो न पत्ताकस्मा मम नार्य निरीक्षितः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः
मम सर्वकार्याणि शीघ्रं साधय साधय स्वा तस्य धर्मात्मनपत्नी सुषां दशरथ च कथं व्यवहारतो मां तेन जिह्वा भवसीर्धे स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः ह्रास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा असन्देशात् रामश्चातपश्चानुपालनात् नत्मां कूर्मदशि ग्रीवा भस्मां स्मार्ते सा स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नापहर्तुमः शक्यं तया रामस्य धीमतः विधिस्त्वयि विधार्थाया वितो नत्र संशयः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सूर्येण धनदापत्र फलैः समुद्रेण च अपाक्योरं कस्मार्थं धारशौर्यं तया कृतं स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सीताया वचनं श्रुत्वा रावणो राक्षसाद्वः विवोचनेन क्रूरे जानकी अन्ववैक्षदा स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नीलजीवतु सिंहासो महाभुजरूधरः सिंहसत्त्वगतः श्रीमान् दीप्तजिह्वः गरुडलोचनः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा जलाग्रमुग्धप्रां सूचितमाल्यानुलेपनः रक्तमाल्यामृतरः तप्ताङ्गविभूषणः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सुरोणि सूत्रेण मता मेचकेन सुसुमृतः अमृतोत्मधनतेन भुजगेन मुन्दरः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ताभ्यां सपर्पूर्णाभ्यां भुजाभ्यां रक्षेश्वरः सुशिवे अचलसिंहासः शृङ्गाभ्याम् एव मन्दरः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्याम् इवाचलः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि ह्रीं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सः कल्पवृक्षप्रतिमो वसन्ति मूर्तिमान् श्मशानचैत्रिभूतो भूषितो भयङ्करः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अवेक्षमाणो वैदेः कोपसमक्तलोचनः वा शरवणं सिता भुजङ्ग एवने स्वसन् स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आनये वापसम्पूर्ण अर्धहीन मनोवृते नास्यां यमज्ञात्वं सूर्यासिन्निभवो जसा स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इच्छुक्ता मैथिलीं राजा रावण चित्तरावणः सन्निधे सतसर्वा राक्षी घोरदर्शनः स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एकाक्षमे कर्णं च कर्णपरावरणं तथा गोकर्ण्यस्य कर्णिं च लाम्बकर्णी हेमकर्णिकां स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्थिपाद्यो च गोपादीं पादजुलिकाम् एकाक्षीमेकपादीं च पुरुदोपादीं हेमपादिकां स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अतिमात्र शिरोग्रीवो अतिमात्र कुचोदरीम् अतिमात्र नेत्राज दीर्घजिह्वां जिह्वां स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अनासिकां मुखीं गोमुखीं सुकुर्मुखीं यथा मद्वासिका सीता क्षिप्रं भवति जानकी स्वाहा ओम आगच्छ ह्रीं चामुण्डा हेवि चेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सह गव्रः
मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदा कुरुत राक्षसः सर्वाः क्षिप्रं समेत्य परितुलोमान् लोमयस्य सावधानादिवेदनेः आवज्यत विधिर्दृश्योसमनेन च स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति व्रतसमाधिश्चाराट्येन्द्र पुनः कामन्य परितात्मा जनकी परित चेत् स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं महिस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उपगम्य तदक्षिप्रा राक्षिधान्यवालने परीक्षितग्रीवा इदं वचनमब्रवीतु स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मया क्रीडा महाराजा सीताया किं तवानया विवरणया कुर्मणया मानुषा राक्षेश्वर स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नो नमश्च महाराजा ना दिव्यान् मुखसत्वान् विदासमनस्यष्टः त्ववावलार्चितान् स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अकामं कामयनस्य शरीरमुपतच्चिदे उपधप्यते इच्छन्ति कामयनस्य प्रीतिर्भवतु शोभनः स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवमुक्तस्तु राक्षसो समक्षिप्तो सुधोपरि प्रहासान् मेघशङ्कासो राक्षसः सा न्यवर्तदा स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा परिषदा साधसिग्रीवाकम्पयने विद्रिं स्वर्णात् भास्करवर्णाभं प्रवेश निवेशनं स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा देवगन्धर्वकन्याश्च न कन्यस्य सर्वतः परिवार्यधिग्रीवं विशस्तं गृहोत्तमं स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा मैथिली धर्मपरा अवस्थितां प्रवेपमाना बर्वर्श्रावणः विहासितमुद्रेण मोदः स्वमे विस्मरवेश भास्करं स्वाहा इच्छर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुंदराकांडे त्रयोविंश स्वर्ग प्रारंभ ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इत्युक्त्वा मैथिलीं राजा रावणः चतुर्रावणः सन्ध्यस्यत सर्वा राक्षसी घोरनिजामः स्वा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा निष्क्रान्ते राट्येन्द्रतो पुनरन्तःपुरङ्गदे राक्षसो विहृस्तसा सीता समुद्रध्रुव स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः सीतां भागम्या राक्षकृतमुचितः परं पुरुषा वाचा वैदेः वेदमपरमन् स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पौलस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्यत्वं सीतेन भुवंशे स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदा जटानाम राक्षी वाक्यमर्वितमां त्रिपुरतां रक्षे सीताङ्कृतलोधरीं स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रजापतीनां शृण्वन्तु चतुर्थो यः प्रजापतिः मानसो ब्राह्मणः पुत्रः पुलस्त इति विस्तृतः स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं साहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पौलस्तस्य तु तेजस्वी महर्षि मानससुतः नाम्ना विश्रमाण प्रजापति समप्रभ स्वाहा ओम आगच्छागच्छाय म्रीं चामुण्डा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः
आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तस्य पुत्रो विशालट्टी रावणो सुतरावणः तस्य तुम्राक्षेन्द्रश्च भार्यं भवतुमार्षे भवयुक्तं च सर्वाङ्गी वाक्यं किमनानुमनिषे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तदा अर्जटानमाराट्टी वाक्यवृत् इवच्चनेन कुपात् मार्जार सुदृशे क्षणा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा येन देवाः त्रयस्त्रिंशात् देवराजश्च निर्जिताः तस्य तुम्बाराक्षसेन्द्रश्च भार्या भवतुमार्षे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा वीर्यो युक्तस्य सौरस्य संग्राम विवर्तना बल्लो वीर्युक्तस्य पार्यत्तंगुमलप्से स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततु सुप्रसारमाराट्टी कुरुतमुच्चदा वार्तयन्ते तदा घोरा इदं वज्रम प्रवीत स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा इदं प्रियां बहुमता भार्या चित्ता राजा महाबलः सर्वस्याञ्ज महाभगातामुपेष्यति रावणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा समृद्धं श्रीसहस्रेण नानार्थोपसदाम् अन्तःपुरसमाचात्वमुपेष्यति रावणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अन्याद् विकटानामाराट्टी वाक्यमृत् असंगुरु देवतायुधेन गन्धर्वदानवाः निजिते स्मृयेन शतेवार्षमुपागतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तस्य सर्वसमुद्रस्य रावणस्य महात्मनः किमद्यम्राट्येन्द्रस्य भार्यात्वमनात्साद मे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततः सुदुर्मुखी नाम राक्षसी भाग्यमुपरीत् यस्य सूर्यो न तपति भीतो यः स्मर्तः न भाति सीतामङ्गा किं तस्य न तिष्ठसि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा पुष्पे पुष्पवृष्टिं दर्व्यो मम चुरस्य वै भयात् शैलासु प्रपाणयं जलदे चदा चिदे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तस्य नैरद्राजस्य राजराजस्य ओमनि किं तं न कुरुषे बुद्धि पार्यार्थी रावणस्य हे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा साधुते तदुतो देवी कर्तुं सद्भावनि गृहाण सुसुधवाक्यानि यथा न भविष्यसि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि सुन्दराकाण्डे चतुर्विंशः सर्गः प्रारम्भः ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततः सीतामुपागम्य राक्षसो विकृतार्णाः पुरुषं पुरुष्याव नारीमूचस्थं वाक्यम प्रियं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा किम् अन्तःप्रेषिते सर्वतोमनोहरे महार्वसेनेविदे तवास मन्वनिषे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः आस कब्रिम हिस कब्रिम हुस कब्रिम हुस कब्रिम सह कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा मानुषी मानुषस्थं पार्यत्वमुमनसे मृत्याहार मनोरामात् रात्वं जतुभुक्षि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा त्रैलोक्यमसभोक्तारं रावणं राक्षेश्वरं भर्तारमुपसंज्ञा विहारस्य यदा सुखं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा मानुषी मानुषं त्वं राममिच्छ स्वप्निक राजित् भ्रष्टमसिद्धं विक्कलं तमनं ते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा राक्षसानां वचसुत्वा सीतापुत्रनिवेशना नेत्राभ्यां सुरपूर्णाभ्याम् इदं वचनमब्रवीतु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा इदं लोकवतिष्ठा उदार्थ संकृता नैतमनस्वाक्यमे कल्विषमृतवादिव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा राक्षसानां वचसुत्वा सीतापत्निवेशना नेत्राभ्यां अश्रुपूर्णाभ्याम् इदं वचनमब्रवीतु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा इदं लोकवितिष्ठा उदार्थ संगता नैतमनस्वाक्यमे कल्विषं मृतवादिव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा नामर्षि राक्षसस्य भार्या बुधमर्षि कामं कथमाश्रमाना करिष्यामुः च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा हीनो वा राज्यहीनो वा यो मे भर्ता समय गुरुः तं नित्यमनुरक्तोऽस्मि यदा सूर्यं सुवच्चरा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा यदा सचि महाभागा शुक्रं समुतिष्ठते अरुन्धति वसिष्ठं च रोहिणी शशिनं यदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा लोपामुद्रा यदा गच्छ सुकन्या च वनं यदा सावित्री सत्यवती च कपिलं श्रीमती यदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सौदुषमदयन्ति वा केसरी सगरं यदा नैषधं दमयन्ति वा दैमीपति मनोवृता तदा श्वागरामं रमापति मनोव्रता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सीतायाः वचनं श्रुत्वा रावणं राक्षसः क्रुद्धमूर्छितः वर्तयन्ति स्म वृषेर्भक्ति रावणचोत्तः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा अवलेना स निर्भक्त्योन्मान् सुमातृमे सीता सन्तार्जिता स राक्षसी रसृणोत्कवि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ता अभिक्रम्य संकृता वेपमाना समतदा पुरुषं संलिप्तान् प्रलम्बान् दुष्णच्चिदान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ऊचश्च परमकृताः परगुरुश्च परस्वधान् नैयमरुत् भर्तारं रावणं राक्षादिभं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सम्भार्च्यमाना भीमापि राक्षसा पुराणा सा भाष्पापमार्जन्ति सिंसुमां तामुपागमन्तु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ततस्सा सिंसुमांशिता राक्षसा समावृता अभिगम्य विशालक्षौ
विशाल क्षेत्रस्थो सगुपरिप्रदा स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तां कुशां धेनुवदनां मलिनामृतारिणीं वर्तायां च किरेशिता निर्चशां तां समन्ततः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततस्सा विरता नम राष्ट्रीय भीमदर्शन अब्रवीत गुप्ताकारा कलाला निन्नुदोदरे स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सीता पर्याप्त महादेव वर्तु स्नेहो निदर्शः सर्वत्र दिगृतमुद्रे व्यसना उपकल्पते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा परिदुष्टोऽस्मि भद्रान्ते मानुषेस्ते कृतो विधिः ममापि तं वच पूज्या ब्रुवञ्च गुरुमेधिः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा रावणं भजभर्तारं सर्वरक्षसां विक्रान्तं रूपं च सुरेशं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कुरुपुणं राम चुक्ता रावणमास्त्रिया स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा दिव्यांगरागा वैदेही दिव्याभरणभूषिता आद्या प्रभुः सर्वेषा लोकानां ईश्वरी भव स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अग्ने स्वाहा यदा देवी सचिवेन्द्रस्तुमनि किन्तु रामेण वैदेही कृतनेन गतायुषा स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा एतदक्तं जमावक्यं यदा त्वं न कुरुष्ये अस्मिन् मुहूर्ते सर्वस्य भक्षिष्यामि एव वयं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अन्याद् विकटानाम लम्बमान भयोधरा अब्रवीत् गुप्ता उष्टि मुज्यम गर्जते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा बहु अप्रियेण रूपाणि वचनानुसुधर्मदे अनुकुरुसामदच्च सोडानतोमैधिः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा न च नः कुरुषे वाक्यं हितं कालपुरस्कृतम् आनीता समुद्रस्य परमन्येतरासुदं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा रावणान्तः पुरं घोरं प्रविष्टा चास्मेधे रावणस्य गृहे वृद्धा अस्माभिः सुरक्षितं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा नत्वां शक्तिभरित्रादो अव साक्षात् पुरन्दरः कुरुक्षेत्रवादिन्या वचनं ममैधिः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अलमस्तु पर्वतेन चित्तशोकमनर्थं भज प्रीतिं च हर्षं च चेदितां निचितैनिधां स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सीता राक्षसराजेन सह क्रीडा यदा सुखं ज्ञानाभि यदा वीरो श्रेणुं यवनमद्रुवं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा एवि चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सीते राक्षसराजेन सह क्रीडा यदा सुखं ज्ञानासिभिः यदा वीरो श्रेणा यवनमद्रुवं स्वाहा
ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा यावन्नत् यदि क्रामात् तावत् सुखमवाप्नुहि उज्जनानि च रम्याणि पर्वतो वनानि च स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सः राक्षसराजेन शरत्व मधुरेक्षण श्री सहस्रिणी देवी वसे सास्यन्ति सुंदरी स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा रावणं तं भर्तारं सर्वराक्षसाम् उत्पाट्यवादी वृद्धिं भक्षिष्यामि यदि मे यावत् वाक्यं यदावत् करिष्ये स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तथा चण्डोदिनी नाम राक्षसी कुरदमूर्छिता परमैन्ति महाशूला इदं वचनमब्रवीत् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा इमां हरिणलोलाक्षी तरासित्कमव्योधरां रावणेन वृता दौर्देवे महानुभूत स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा यक्रोत्प्लेह मदोत्पन्नं हृदयं च समान्धरम् आन्तराण्यं खादेमतिमेमति स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ततस्तु प्रगसानमा राक्षी वाक्यमब्रवीत् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा कण्ठभाश्चान्न संशयाः पीडयामः किमासिदे न वेचितां दतोराज्ञे मानुषे सा वृत्तेति स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा नात्र कच्चन सन्देहः खादते सवक्षसि तदा अजामुखी नाम राक्षी वाक्यमब्रवीत् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा विशस्य मां तद सर्वान् समान् कृतबीलकान् विभजामत सर्वा विभोधभनरुचिते पेयमानितांशपुरं लेज्यवच वचुम्बुः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तथा शूर्पणखा नाम राक्षी वाक्यमब्रवीत् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा अजामुख्या दत्तमे तदेव रोचिते सुर आनयिताक्षपुरं सर्वशोक विनाशिनी मानुषं मां समासज्जा नित्यामोदोनिकं लां स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा एवं संभार्यमाना सा सीता सुरसुदोपमा राक्षसाभिसुगोराभि धैर्यमुज्जुच्रोते स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे पंचविंश सर्ग प्रारम्भः ओम ऐं ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तदा तासामधिन्तीनां वृषं दारुणं बहु राक्षसीनां सौम्यानां रुरोध जनकात्मजा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा एवम् उक्त्वा वैदिः राक्षसवनस्सनिवाच परमभक्ता पाठ्यगद्गदयागिरा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा ना मानुषी राक्षसी मर्यावतुमर्षि कामं खादतमा सर्वा न करिष्यामि वो वच स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सा राक्षसी जगतासितु सुता सुरसुदोपमा ना शर्मलभेतुकार्ता रावणेन चिरचिदा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः
हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा पेपते स्वादिकं चिता विसन्धि वाङ्मात्मनः वने योध परिभृष्टा रुकी कुकीरिवार्ता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सा अशोकांसि विपुलां शैकामालं विभुषितां चिन्तयामः सुकेन भर्तारमग्रमानसा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सा स्नापयन्ति विपुलो नेत्र स्तनो नेत्र जलस्तवैः चिन्दयन्ति न अशोकं च तदा मधिगच्छति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सा वेपमाना पत्ता परवातेकद्रे यथा राक्षसीनां यत्रस्सा विवर्णवदना भवत् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तस्या दीर्घ विपुला विपेञ्चासितिया तथा तद्दुर्षे कंपनी वेले याळी प्रसर्पति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सा निःश्वसन्ति दुःखार्थः शोकपथियतना अर्थावसुश्रुणि मैथिली विल्लापः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा हा रामेति च दुःखार्था हा पुनर्लक्ष्मणेति च हा स्वस्त्रमकौसल्ये हा सौमित्रेति भावनी स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यत्र हा सुश्रमकौसल्ये हा सौमित्रेति भावनी स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लोक प्रबोध सत्ययं पंडितैः समुदावृतः आकाले दुर्लभमुच्यो श्रिया वा पुरुषस्य वा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यत्राहम् एवं क्रूराभिः राक्षावरिवार्धिता जीवामहि नारमेण मुहूर्तमुपयुक्ता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा एषा अल्पपुण्या कुर्पणा मनसि च्यवत्तो समुद्रमध्ये स्नौः पूर्णा वायुवेगे रिवाता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा भर्तारं तमपश्यन्ति राष्ट्रीयसमागता शीतामि खलु शोकेन कूलं तोयितं मदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा तं पद्मदलपत्राक्षं च विक्रान्तगामिनं धन्यापश्यन्ति मेनादं कृतज्ञं प्रियवादिनं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा सर्वदा तेन हीनाय ग्रामीणे युक्तात्मना तीक्ष्णं विषमासज्जं दुर्लभं मम जीवितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा कीदृशं तु मया पापं पुरा जन्मान्तरे कृतं येन तं प्राप्य दुःखं मया घोरं सुदारुणं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा जीवितं तत्इच्छामि शोकेन हतावृता राक्षसा विरक्षन्त्यो रामो नासाचिदेव या स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय सदय स्वाहा दिगश्चुकलमानुष्यं दिगश्च पर्वचितां नासिक्यम् आत्मविचिक्तम् आत्मजिन्देन जीवितं स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये
सुंदराकांडे आदिकाव्ये सुंदराकांडे षड्विंश स्वर्ग प्रारंभः ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा परिचुक्ता शुभकीर्त्य वा भ्रमन्ता जनकात्मजा अधोमुख वलिकबाला विलुमुखी बाला विलुप्तमुचक्रमे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उन्मत्तेव भ्रमत्तेव वरान्तो हिच्येव सूचिति उपवृत्ता किसेरिव विविष्टनिभिः तले स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राघवस्य प्रमुक्तश्च राक्षसा कामरूपिणा रावणेन प्रमुज्याः हानिता क्रोशिति बलात् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राक्षसी वसमापन्ना वर्तमाना सुधारणं चिन्तयन्ति सुदुःखार्ता नाहं ज्योतिमित्वे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नहि मे जीवितानर्दो नैवार्थेन चिवोष्णैः वसन्तो रक्षिमज्ये विनारं महारथं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आस्मसारमिदं नूनं अदाब्जाजरामरं हृदि मम येनादं नादुकेन सेरिते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दिक्ममानार्यं वह्यं तेन विना विना कृता मुहुर्महार्तमवृक्षामि जीवितं भवजीविता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा काचमे जीविता श्रद्धा सुखे वा तं प्रियं विना भर्तारं सागरन्ताय वसुधाय प्रियं वदं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा बीजितां मक्षतामपि शरीरं विसृजाम्यहं न चाप्याहं चिरं दुःखं सेहेयं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चरणेन नापसव्येन न स्पृशेयं न साचरं रावणं किं मुनरेऽहं कामयेकं विकर्वतं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रत्यागतं न जानाति नात्मनं नात्मनकुलं यो नृसिंहस्वभावेन मां प्रार्थयेतिमिच्छति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा छिन्ना भिन्ना विभक्ता वा दीप्तो वाग्नो प्रदीप्ते रावणं कुलोपतिष्ठेयं किं प्रलापेन वच्चिरं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ख्यातप्राज्ञोकृतज्ञश्च सानुक्रोशस्य राघवः शत्रुतोर्नक्रसो सङ्ख्येमभ्याक्षन्त्येतु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राक्षसानाञ्च सहस्राणि जनस्थानि चतुर्दश ये नैके निरस्तानि सा मां किं नाभिपच्यते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विरुद्धा रावणेनः अल्पविद्येन रक्षसा समर्थः खलु वर्ता रावणं हन्तुमावे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विरोधोदण्डकारण्ये येन राक्षसभङ्गः रणे रामिणीनितः सा मां किं न विवच्यते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा काममध्य समुद्रश्च लङ्केयं दुष्प्रदर्शन न तु राघवाणानां कतुरुदे विच्यते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा किन्नु तत्कारणाय रामो विष्णुपराक्रमः किन्नु तत्कारणाय रामो दुर्पराक्रमः राक्षसावृता भार्या इष्टाभ्यवुचितः स्व ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्व ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्व ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यस्ता मां जानीता शंखे लक्ष्मणपूर्ज ज्ञानानपदेशे दुष्णमर्षिष्यति स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्व ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ऋते धियो अधिगत्वा मां राघवाय निवेद कुरुतराजो अभिसारणे रावणेन निपातितः स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्व ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय कृतङ्कर्मः मां तथा व्युपचिता तिष्ठदारवणं देवृद्धानाभिजटायिषा स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यदि मामाह जानीयात् वर्तमानं स राघवः अद्यमाने विकृतः कुर्यालोकं रक्षां स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विधिमे च पुरीलङ्का शोषे च मोदितिं रावणस्य च नीचश्च कीर्तनाम च नास्येत् स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततो निहतनाथानां राक्षीणां गृहे गृहे यदाहमेवावृत्तं तदा भूयो न संशय स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विच्चेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अनिष्ट्वा रक्षसां कुर्यात् रोम स लक्ष्मणः नैताभ्यां रिपुदृष्टा मुहूर्त अभिजीवति स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चिता धूमकलपदा कुरुद्रमण्डलशङ्कला अचिरेण लङ्केयं श्मशानसदृशी भवेत् स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अचिरेणैव कालेन प्राप्य मे मनोरथं दुष्पास्तनाय वाक्चाद्य सर्वेषां भो विपर्ययं स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यादृशानि यदृश्यन्ति लङ्कायाः सुमारभे अचिरेण कालेन भविष्यति ततः प्रभा स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नूनं लङ्का अते पापे रावणे राक्षसादमे शोषं यास्यति दृशा पर्वदा विधवायुधा स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पुण्योच्चमुत्ताजा नष्टवर्ती स राक्षसी भविष्यति पुरीलङ्का नष्टवर्ती यदाङ्गना स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे सुरोष्ट्यां रचरादीनां दुःखार्तानां हर्धनं स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शान्धकार हतोजता हत राक्षसमङ्गवा भविष्यति पुरीलङ्का निर्तिग्धारामसायिके स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यदि नाम सा सुरमां रामो रक्तान्तुलोचनः जानीया वर्तमानां हि रावणस्य निवेशने स्वाहा ओम आगच्छागच्छायि ह्रीं क्लीं चामुण्डा ये विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अनेनेतु नृसिंहेन रावणाधमानमे समयोस्तु निर्दिष्टा सस्य
कालोयमागधः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सचिमे विहितो मृत्युः अस्मिन् दुष्टेन वर्तते अकार्यं येन जानाति नैऋताः पपकारिणः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा किन्वा नगुणा किञ्चित् भाग्यक्षयो मम शीलामि योहं सीतां रमिणा हीनामुख्येन भवनी स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा श्रियो मे जीवितामृत्युविहीनाय महात्मनः रामः क्लिष्टशूरात् शत्रुशूरा निवारणात् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अथवा न्यस्सहस्रातो वने मूलफलासनो भ्रातरो नरश्रेष्ठो समृतो वनगोचरो स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अथवा रक्षेन्द्रना रमणेन धरात्मना छद्मना गदितो सुरो भ्रातरो रामलक्ष्मणो स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सोऽहमेवं गते काले वर्तुमिच्छामि सर्वदा न च मे विहितोऽस्मिन् अस्मिन् दुःखोऽपि वर्तते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा धन्याकुल महात्मानो मुनयशक्तिर्विशाः चितात्मानो महाभागा एषा नास्ताः प्रिया प्रिय स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा प्रियान्न समभिदुःखम् अप्रियं दधिकं वयं वा अपि चेताभ्यां हे विजये नमस्तेषां महात्मनां स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सोऽहं साहं युक्ता प्रियारविना रामेण विद्युतात्मना प्राणं सख्यामि पापस्य रावणस्य गतावसं स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे सप्तविंश सर्ग प्रारम्भः ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा इत्युक्त्वा सीतया घोरा राक्षकुटमुचितः काच्चिजिकुतदा कञ्चुं रावणस्य धरस्वनः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततः सीतामुपागम्य राक्षसो विकृतः घोरधरसनः पुरःपर्शमेकार्धो अनाथतोता परमन् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अद्य दिनं भवानार्ये तवानार्ये सीदेव विनच्ये राक्षस्यो भक्षिञ्चन्ति मांसमेध यदा सुखं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सीतां ताभि अनार्याभि दुष्टा सन्तार्जिता राक्षसी तिरिजटावृद्धा सीना वाक्यमब्रवीत् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा आत्मनं खादता नार्या न सीतां भक्षिष्यति जनकस्य सुधामिष्टा सुषां दशरथस्य स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा स्वप्नाहाज्यमया दुष्टो दारुणो रोमहर्षणः राक्षसानाम् अभावय भर्तुरिच्छा जयाय च स्वाहा ओम आगच्छ ह्रीं क्लीं
चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवमुक्त्वा त्रिजटा राष्ट्रकृतमुच्यतः सर्वं एव ब्रह्मन्वितः त्रिजटा तमिदं वच स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कथय स्वतया दुष्टः स्वप्नोऽयं कीदृशो निधिः तासां सत्त्वान्तवचनं राष्ट्रीनाम कच्छतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उवाच वचनं काले त्रिजटा सम्प्रसं स्तुम्भ जयजदंत भयी दिव्या शिविका अंतरक्षकां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा युक्तामं संस्त्रीणा सुयमास्ताय राघवः शुक्लमाल्यामृतरो लक्ष्मणेन सह गतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा स्वप्ने च यमादुष्टो सीता शुक्लां रावृता सागरेण परिचित्तं श्वेतं भरतमासदा रामेण संगदा सीता भास्करेण प्रभाविता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राघवस्य मया दुष्टा चतुर्दन्त महागजम् आरूढ़ शैलशंकासं चचार सहलक्ष्मण स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततस्सो नरसार्दूलो दीप्यमानो सदी सह शुक्लमाल्यामृतरो जानकी परिभूषितो स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तथा तस्य नखश्चाग्रे कोशासतन्त्रः भर्ता परगृहीतस्य जानकी स्कन्दमाश्रिता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भर्तरङ्कः समुत्पश्चात् कमलोचनः चन्द्रसूर्यो मया दुष्टो बाण्डः परिमार्जिते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततस्साभ्यां कुमाराभ्यां हास्य गजोत्तमः सीताया च विशालक्षा लङ्काया उपरस्थितः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पाण्डुरार्षयुक्तेन रथेन सुजा स्वयं यो यदाकुत्सा सीताया सह भार्या स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शुक्लमाल्यामृतरो लक्ष्मणेन सह गतः ततोऽन्यत्र मया दुष्टो रामो स च पराक्रमः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लक्ष्मणेन सह भर्त्रा सीताया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः एवं स्वप्नया दुष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भर्त्रा सीताया सह भार्या स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा न हि रामो महादिजा शिक्षाच्युतं सुरासुरैः राक्षसे अभिजान्येरः सर्गमभिजनोरिव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रावणस्य मया दुष्टः क्षितो शैलसमुच्छितः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडाय विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रक्तवासा विपन्मतः खरवेन कृतसृजः विमानः पुष्पादित्य रावणपत्तापभि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा कुरुष्यमाणः त्रियादुष्टं न कृष्णां रप्नः रथेन कृहिक्तेन रक्तमाल्यानलेपनः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा हिमस्थैलमसन्दुच्च भ्रान्तचित्ताकुलेन्द्रियः गर्दमेन यो शीघ्रं दक्षिणादस्मात् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा पुनरेव मया दुष्टो रावणो राक्षेश्वरः पतितो उक्तिरूपमो कर्दवो मोहितः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा सासोत्ताय सम्भ्रान्तो भयार्तो मदिफलः उन्मत्ते दिक्पासो दुर्वाक्यं प्रलापनं बहु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा दुर्गन्धं दुस्सहं घोरं तिमरं नरकोपमं मलपङ्कुप्रवस्यादो मग्न तत्र सरावणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा परशुतो दक्षिणामसः प्रविष्टो गतमार्धं कंठे द्वादशग्रीवं प्रभतारक्तवासिनी स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा कालीकर्तमलिप्ताङ्गी दिशं यां यं प्रकर्षति एवं तत्र मया दुष्टो कुम्भकर्णो निशाचरः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा रावणस्य सुता सर्वे तुष्टाः शैलसमुच्चिताः वराहेण दशग्रीवः सिंसुमारेण इंद्रजितो पुष्टेन कुम्भकर्णश्च प्रीतो दक्षिणां दिशं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः सर्वकार्याणि शीघ्रं साधयसते स्वाहा एकतत्र मया दुष्टः श्वेतचित्रो भीषणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा शुक्लमाल्यामृतः सकलगन्धारलेपनः शङ्खधीर्धुमनिर्घोषे नर्तगीतिरलङ्कृतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा आरुह्य शैलशङ्कासु मेघस्तनस्तुनं चतुर्दन्तं गजन्दिव्यं हस्ते तत्र विभीषणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा चतुर्भिः सचिवैः सार्धं विहाय सोमस्थितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा पिबतां रक्त्वा समाजस्य मया दुष्टा गीतावादित्रिणसरः पिबता रक्तमाल्यानां रक्षां रक्त्वा सां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा लङ्काजयं मुरीरम्ये समाजरतिकुञ्जरा लङ्का सागरे पतिता दृष्ट्वा भग्नो गोपुरतोरणा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा लङ्का दुष्टा मया स्वप्ने रावणीनां रक्षिता दग्धा रामस्युतिना वाडरेण तरस्सुना स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा पीत्वा तैलं प्रमृत्वा च प्रपञ्चो महास्वनः लङ्कायामस्मरोक्षाय प्रविष्टा राक्षसश्रियः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधयसते स्वाहा
कुंभकर्ण अधियास्य मे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं कुर्या प्रविष्टा गोमय हृदये स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः ओम सर्वकार्याणि शीघ्रं साधय स्वाहा अपगच्छतु नास्यद्धं सीताम् अवसरागवः घातयतु ममर्षि सर्वं सार्धं राक्षै स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः ओम सर्वकार्याणि शीघ्रं साधय स्वाहा प्रियां बहुविधा पर्या वनवास मनुव्रतां भर्तायां त्यज्यतां वापि नानुपश्यन्ति राघवः स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तदिनं कुर्वाक्यैर्वा शान्तमेव विधितां विजय च वैदेः एतद्दिमरोचिते स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा यस्यामेवं विधं सुक्नो दुःखदाया प्रदुष्यते सा दुःखे विधिर्मुक्ता प्रियप्राप्तोनुत्तमं स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा भज्यताम् अभयाच्यद्धं राक्षसा किं विवक्ष्य राघवार्धभयं घोरं राक्षाणां वस्तुतः स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा प्रणिप्रात प्रसन्ना हि मैथिली जनकात्मया हामेशो परित्रातु राक्षसो महतो भयातु स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अभिजयश्च विशालक्ष्ये तस्ना किञ्चुबलक्ष्ये विरूपं चाङ्गीषु सुसूक्ष्मबलक्षणं स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा छाया वैगुण्यमात्रां तु शङ्के दुःखमस्थितम् अदुःखार्वा इमां देवी हाय सुमस्थितं स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा हार्दसिद्धिं त्वैदेय्या पश्चिम्यां व्यवस्थितं राक्षसेन्द्रिणा विजयं राघवस्य च स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा निमित्तभूतमेतत्तु श्रोतमस्यामहत्प्रियं दृश्यते स्फुरस्फुटः पद्मपत्रिविहायितं स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा एषश्च यशोदश्च दक्षिणाय दर्शनः अकस्मात् वैदेः पूरेक प्रकम्पते स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा करेण हस्तप्रथमः शिवचूर्णत्वः वेपमानशुचितिः राघव प्रतिष्ठितं स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा पक्षी शेकानल्यां प्रविष्टः पुनः चोत्तमशान्तवादे सुस्वागतं मदीर्यनः पुनः चोदयन्ति वृष्टः स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततः देवाला वृत्तिविजयर्षिता अवोच तज्जं वयं शरणं हिव स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे अष्टाविंश स्वर्ग प्रारंभः ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सा राक्षसेन्द्र वचो निसंज्ञा तत्रावण सप्रिया विप्रियार्ता सीतावतत्रा सीता भ्रन्ते सिंहापन्या गिजराजकन्या स्वाहा ओम आगच्छामि ह्रीं क्लीं चामुण्डायै विच्चेरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा।